आकारो व्याप्तं येन चराचरं तद्पदं दर्शितं येन तस्मै श्री गुरुवे नमः। पाराशर गुरुभ्यो नमो नमः। अनंतकोटि नमस्कारान् च समर्पयामि। हरिः ओम। स्वस्ति न इंद्रो वृद्धस्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तारक्षो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। पृखदस्वामरुतः वृष्णिमातरः सुभञ्जावानो विदथे कुजमयः, अग्निजिह्वामनवः शूरचक्षसो विश्वे नो देवा अवसागमन्निह। भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गस्तुष्टवागुंसस्तनूभिर्वसेमहि देवहितं यदायुः। सतमिन्नु शरदो अन्ति देवा, यत्रा न शकराधरशन्तनूनां पुत्रासो यत्र पितरो भवन्ति मानो मद्यारिरीखतार्युर्गन्तो। अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः, विश्वे देवा अदितिः पञ्चजना, अदितिर्जातमदितिर्जने त्वं मा द्यौः शान्तिरन्तरिक्षगुं शान्तिः, पृथिवी शान्तिरापः शान्तिरोषधयः, शान्तिः वनस्पतयः, शान्तिर्विश्वे देवाः, शान्तिर्ब्रह्म शान्तिः, सर्वगो शान्तिः, शान्तिरेव शान्तिः, सामा शान्तिरेधि यतो यतः शमीहसि ततो नो अभयं कुरु। सन्नः गुरु प्रजाभ्यो भयन्नः वसुभ्यः विश्वानि देव सवितुर्दूरितानि पराशुवः जगभद्रा तन्नयासुवः। ॐ शान्तिः शान्तिः शान्तिः। सुशान्तिर्भवतु, सर्वा अरिष्ट शान्तिर्भवतु, सर्वा बाधा शान्तिर्भवतु, सर्वा क्लेश शोकादि शान्तिर्भवतु। छोड़ दीजिए, अंदर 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 छोड़ा करा। हाथ में अक्षत पुष्प ले लेना है और सभी देवी देवताओं को नमस्कार करना है, हाथ जोड़ के सर झुका करके। नमस्कार करने से क्या होता है? प्रणाम करने से परिणाम में परिवर्तन आ जाता है। ओम स्वस्ति श्री महागणाधिपतये नमः। श्री लक्ष्मी नारायणाभ्याम नमः। श्री उमा महेश्वराभ्याम नमः। श्री वाणी हिरण्यगर्भाभ्याम नमः। श्री सचपुरंदराद्याभ्याम नमः। श्री मातृपितृचरण कमलेभ्यो नमः। श्री इष्ट देवताभ्यो नमः। श्री कुल देवताभ्यो नमः। श्री ग्राम देवताभ्यो नमः। श्री स्थान देवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो दैव्ये नमः। एतद् कर्म प्रधान श्री लक्ष्मी नारायण देवताभ्यो नमो नमः। पुण्यं पुण्याहं दीर्घं आयुरस्ति भवन्तो ब्रुवन्तु, तेनायुः प्रमाणेन पुण्यं पुण्याहं दीर्घं आयुरस्तु। छोड़ दीजिए भैया। अनंत कोटि नमस्कार।